वेलकम टू ईपीजी पाठशाला प्रोजेक्ट। भवतां सर्वेषां ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः। अहं राष्ट्रियसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणविभागे अतिथिप्राध्यापकरूपेण कार्यरतः अस्मि। अधुना अस्मिन् पाठे अणुदित्सवर्णस्य च प्रत्ययः तथा तपरस्तत्कालस्य इत्येतत् सूत्रद्वयमधिकृत्य बोधयितुमहमिच्छामि। अस्मिन् पाठे अणुदित्सूत्रस्य अर्थः कः तथा अणुदित्सूत्रस्य प्रयोजनं किम्, अणुदित्सूत्रे अविधीयमानपदम् अनः विशेषणं न तु उदितः इति एते विषयाः चर्च्यन्ते। ततः परं तपरसूत्रस्य अर्थः कः, तपरसूत्रस्य नियमत्वं प्रतिपाद्यते। तदुत्तरं तपरशब्दे विग्रहद्वयाश्रयणं तस्य प्रयोजनं च निरूप्यते। ततः प्राक् अस्य पाठस्य ईषत् परिचयम् अत्र अहं दातुमिच्छामि। आदौ अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रं। तस्य अर्थस्तु अविधीयमानः अण् उदिच्च सवर्णस्य संज्ञा स्यादिति। तेन अ इत्युक्ते अष्टादशानाम् अकाराणां ग्रहणं भवति। एवं इ उ इत्युक्तेपि ऋ इति त्रिंशतः संज्ञा भवति। ऋकारलकारयोः सवर्णसंज्ञायाः ऋलुवर्णयोः सावर्ण्यं वाच्यम् इत्यनेन वार्तिकेन सवर्णसंज्ञायाः सत्वात्। एज्वर् इत्युक्ते द्वादशानां संज्ञा भवति, तेषां ह्रस्वो नास्ति। एवं ल इत्युक्तेपि 30 वर्णानां संज्ञा ऋलुवर्णयोः सावर्ण्यं वाच्यम् इत्युक्तत्वात्। अत्र सूत्रे अविधीयमानपदम् अन एव विशेषणं न तु उदितः इति विचारः चर्च्यते। तेन त्यदादीनामः इत्यत्र अकारेण अष्टादशानां ग्रहणं न भवति। उदितः अविशेषणात् कुहोश्चुः इत्यत्र विधीयमानत्वेपि चुशब्देन चवर्गस्य ग्रहणं भवति। तेन जगाम इत्यत्र गकारस्य जकारादेशः सिद्ध्यति। अस्मिन् सूत्रे अण् प्रत्याहारः परेण नकारेण कृतः प्रत्याहारः न तु पूर्वेण नकारेण। एतत् सूत्रं विहाय अन्यत्र अण् प्रत्याहारः पूर्वेण नकारेण कृतः प्रत्याहारः इति एते विषयाः अत्र निरूप्यन्ते। ततः परं तपरस्तत्कालस्य इति सूत्रं। तपरः अण् तत्कालस्य संज्ञो भवति इति तदर्थः। तेन अत् इत्यादयः स्वकालस्यैव संज्ञः भवति। तपरस्तत्कालस्य इत्यस्मिन् सूत्रे अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रात् अण्पदम् अनुवर्तते इत्येकः पक्षः, नानुवर्तते इत्यपरः पक्षः। अण्पदे अनुवर्तिते सति तपरः अण् तत्कालस्यैव संज्ञो भवति इति अस्य सूत्रस्य अर्थः स्यात्। येन अस्य सूत्रस्य नियमत्वं सिद्ध्यति। तपरशब्दे तात्परः तपरः तः परः यस्मात् सः तपरः इति द्विधा विग्रहः आश्रीयते। तेन अवेङ्गुणः इत्यत्र अकारस्य एङः च तपरत्वं सिद्ध्यति। तत्फलं तु रमेशः इत्यादौ प्लुतवारणम्। तपरस्तत्कालस्य इत्यस्मिन् सूत्रे अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रात् अण्निति नानुवर्तते इत्यस्मिन् पक्षे अण् भिन्ने सवर्णग्रहणाय विध्यर्थं भवति तपरस्तत्कालस्य इति इदं सूत्रम्। तेन वृद्धिरादैच् इत्यादौ आकारेण षण्णाम् अपि आकाराणां ग्रहणं तेषां च वृद्धिसंज्ञा सिद्ध्यति इति एतेषां विषयाणां विस्तरेण अत्र प्रतिपादनं क्रियते अस्मिन् पाठे। अत्र पाठे चर्चनीयाः मुख्याः विषयबिन्दवः वर्तन्ते। अस्मिन् पाठे चर्चनीयाः मुख्याः विषयबिन्दवः वर्तन्ते 7। प्रथमः अंशः अणुदित्सूत्रार्थः, द्वितीयः अंशः अणुदित्सूत्रस्य प्रयोजनं, तृतीयः अंशः अविधीयमानपदस्य अण्विशेषणत्वं न तु उदित्विशेषणत्वम् इति, चतुर्थः अंशः भवति अविधीयमानपदस्य उदित्विशेषणे को दोषः तद्निराकरणं च, पंचमः अंशः भवति लन्सूत्रस्थनकारेण अण्प्रत्याहार व्यवस्थापनं। तत्र अंशद्वयम् अण्प्रत्याहारस्य द्विधा सिद्धिं प्रतिपाद्य द्वितीयेन अंशेन लन्सूत्रस्थनकारेण अयम् अण्प्रत्याहारः
कृतो वर्तते इत्यत्र प्रमाणम्। ततः परं षष्ठः अंशः भवति तपरसूत्रार्थः। आदौ तत्र प्रथमे अंशे तपरसूत्रस्य अर्थनिरूपणं, तत्रैव द्वितीये अंशे तपरसूत्रस्य नियमत्वकथनं च प्रतिपाद्यते। तदुत्तरं सप्तमः अंशः भवति तपरशब्दे विग्रहद्वयाश्रयेण प्रयोजनं। तत्र तत्पुरुषसमासोऽपि क्रियते, बहुव्रीहिसमासोऽपि क्रियते। तत्र प्रथमे अंशे तत्पुरुषसमासस्य प्रयोजनं, द्वितीये अंशे बहुव्रीहिसमासाश्रयणस्य प्रयोजनं च निरूप्यते। इत ऊर्ध्वम् एतान् विषयान् अधिकृत्य विस्तरेण चर्चां कुर्मः। अणुदित् सवर्णस्य च प्रत्ययः इत्यादौ अस्य सूत्रस्य अर्थं पश्यामः। अन् उदित् सवर्णस्य च अप्रत्ययः इति पदविभागः अत्र द्रष्टव्यः। प्रतीयते इति प्रत्ययः अर्थात् विधीयमानः इत्यर्थः। प्रतीयते विधीयते इति प्रत्ययः अर्थात् विधेयभूतः इत्यर्थः। न प्रत्ययः अप्रत्ययः अविधेयः अविधीयमानः इत्यर्थः। अण् इति लन्सूत्रस्थनकारेण कृतोऽयं प्रत्याहारः। उत् इत् यस्य सः उदित्। अविधीयमान इत्येतत् अण एव विशेषणं न तु उदितः। एकस्मिन् विधिसूत्रे त्रयः अंशाः भवन्ति, उद्देश्यः, विधेयः, निमित्तम् इति। अविधीयमान इत्येतत् अण एव विशेषणम् इत्यतः अविधीयमानः अन् स्वसवर्णानां वाचको भवति। एवं उदित् विधीयमानो वा भवतु अविधीयमानो वा भवतु स्वसवर्णानां वाचको भवति इति सूत्रार्थः सिद्ध्यति। सवर्णसंज्ञा तुल्यास्य प्रयत्नं सवर्णमिति सूत्रेण विहिता आसीत् पूर्वं। समानस्थानाभ्यन्तर प्रयत्नवतां वर्णानां परस्परं सवर्णसंज्ञा भवति इति तेन सूत्रेण प्रोक्तम्। एवं सति अकारस्य सवर्णा के इति वयम् आलोचयामश्चेत् अत्वजात्याक्रान्त ह्रस्वदीर्घप्लुताः 18 वर्णाः एव अकाराः एव तत्सवर्णाः भवन्ति। तथा च एतत् सूत्रबलात् अकारेण स्वसवर्णानां ग्रहणं भवति। तेन अ इत्युच्चारिते सति 18 अकाराः उपस्थिताः भवन्ति। एवं इ उ ऋ इत्येतेषां वर्णानाम् उच्चारणे तत्तत्सवर्णाः उपस्थिताः भवन्ति। एवं च आहत्य उद्देश्यभूतः अण् निमित्तभूतः अण् एव स्वसवर्णान् गृह्णाति। उदेत् उदित् उद्देश्यो वा भवतु विधेयो वा भवतु निमित्तं वा भवतु स्वसवर्णान् गृह्णाति इति सूत्रार्थः सम्पद्यते। इदं सूत्रं किमर्थम् आरब्धम्, अणुदित् सूत्रस्य किं प्रयोजनम् इति भवति अग्रिमः अस्माकं विषयः। माहेश्वरसूत्रेषु आ इ उ इत्येवं दीर्घप्लुतानां वर्णानाम् अनुपदेशात् सुधी उपास्यः इत्यत्र दीर्घस्य ईकारस्य इक् प्रत्याहार अप्रविष्टत्वात् एवं इति आह इत्यस्मिन् लक्ष्ये आकारस्य च अच् प्रत्याहार अप्रविष्टत्वात् इको यणचीति सूत्रेण एनादेशो न स्यात्। एवं सति शुद्ध्युपास्यः इति रूपं वा इत्याह इति रूपं वा न सिद्ध्येत्। एवं देव आलयः इत्यत्र आकारस्य अच् प्रत्याहार अप्रविष्टत्वात् अकस्सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घो न स्यात्। तेन देवालयः इति अभीष्टं रूपं न सिद्ध्येत्। एवं अन्येषां बहूनां लक्ष्याणाम् असिद्धिः स्यात्। अतः एतादृश लक्ष्यासिद्धिरूपदोषपरिहाराय सूत्रमिदम् आरब्धम्। अतः दीर्घवर्णानाम् अपि तत्तत् प्रत्याहार प्रवेशार्थम् इदं सूत्रम् आरब्धं दृश्यते। एतत् सूत्रबलात् अ इ उ इत्यादिभिः वर्णैः स्वसवर्णानां दीर्घप्लुतानां ग्रहणात् तेषां वर्णानां च उपस्थित्या माहेश्वरसूत्रेषु तेषां वर्णानाम् अनुपदेशेऽपि तत्तत् प्रत्याहारवाच्यत्वं सिद्ध्यति। तेन सुधी उपास्यः इत्यत्र दीर्घः यः ईकारः सोऽपि अच् प्रत्याहारवाच्यत्वं प्राप्नोति। एवं इति आह इत्यत्र यो आकारः सोऽपि अच् प्रत्याहारवाच्यत्वं प्राप्नोति। तथा च शुद्ध्युपास्यः इत्याह इति रूपसिद्धौ न किञ्चित् बाधकं दृश्यते। एवं देवालयः इत्यादावपि
रूपसिद्धिः बोध्या। एवं रीत्या बहूनां लक्ष्याणां सिद्धिश्च जायते अनेन सूत्रेण। तथा च अणुदित् सूत्रबलेन माहेश्वरसूत्रे उपदिष्टैः ह्रस्वैः वर्णैः दीर्घानां प्लुतानां च ग्रहणे तत्प्रत्याहारवाच्यत्वम् अप्राप्तवतां तेषां दीर्घप्लुतानां वर्णानामपि एतत् सूत्रबलात् तत्तत् प्रत्याहारवाच्यत्वं सिद्ध्यति इति महत् प्रयोजनं वर्तते। तद्वारा बहूनां लक्ष्याणां सिद्धिश्च जायते इति अस्य सूत्रस्य प्रयोजनं निरूपितम्। इत ऊर्ध्वम् अत्र सूत्रे यद् अभिधीयमानपदं वर्तते तत् कस्य विशेषणम्? अणः विशेषणं वा उदितः विशेषणं वा उत उभयोरपि विशेषणं नास्ति वा इत्येवं विचारः अत्र प्रस्तूयते। अत्र सूत्रे अभिधीयमान इत्येतत् अन एव विशेषणं। तेन उद्देश्यभूतः अन् निमित्तभूतः अन् एव स्वसवर्णान् गृह्णाति, न तु विधेयभूतः अन्। तेन त्यदादीनामः इत्यत्र अकारस्य अन्प्रत्याहार प्रविष्टत्वेपि तस्य विधेयकोटिप्रविष्टत्वात् विधीयमानत्वात् अभिधीयमानत्वाभावात् तेन अकारेण स्वसवर्णानां ग्रहणं न। तेन इमम् इत्यत्र मकारोत्तरस्य अकारस्य अनुनासिकत्वं वार्यते। अर्थात् अत्र अभिधीयमानपदम् अणविशेषणमिति कारणात् इमम् इत्यत्र त्यदादीनामः इति सूत्रेण सवर्णग्रहणं वारयित्वा इमम् इत्यत्र मकारोत्तरस्य अकारस्य अनुनासिकत्वं वार्यते। तद्धि आदौ इमम् इति रूपं कथं निष्पद्यते इति पश्यामः। इदम् इत्यस्मात् प्रातिपदिकात् द्वितीयैकवचनविवक्षायाम् अम् प्रत्यये कृते इदम् अम् इति स्थिते त्यदादीनामः इति सूत्रेण इदमः मकारस्य अत्वे इद अ अम् इति जाते अतो गुणे इति सूत्रेण पररूपे कृते इद अम् इति जाते दश्च इति सूत्रेण इदं शब्दस्य दकारस्य मकारादेशे इम अम् इति जाते अमिपूर्वः इति सूत्रेण पूर्वरूपे च कृते इमम् इति रूपं सिद्ध्यति। अत्र अणुदित् सूत्रे अभिधीयमानपदाभावे सर्वविधोऽपि अन् स्वसवर्णान् गृह्णाति इत्यर्थापत्या त्यदादीनामः इत्यत्र विधीयमानेन तेन अकारेण च स्वसवर्णानां ग्रहणात् इदमः मकारस्य स्थाने विधीयमानः अकारः स्थानसाम्यात् अनुनासिकः अकारः स्यात्। यतः त्यदादीनामः इत्यत्र विधीयमानो यो अकारः तेन अकारेण अष्टादशानामप्यकाराणाम् उपस्थितिः। तत्र अनुनासिकः ह्रस्व अकारोऽप्युपस्थितः। अतः मकारस्य स्थाने प्रवर्तमानः अकारः स्थानसाम्यमादाय ह्रस्व अनुनासिक अकारः स्यात्। ततः पश्चात् एवं अनुनासिके अकारे कृते मकारस्य स्थाने इद अम् इति जाते ततः पश्चात् पररूपे कृते इद अम् इति जाते ततः परं दश्च इति सूत्रेण इदमः दकारस्य मकारे कृते इमा अम् इति भवति। इदानीं मकारोत्तरवर्त्यकारः अनुनासिकः वर्तते। इदानीम् अमिपूर्वः इति सूत्रेण पूर्वरूपे कृते पूर्वपरयोः स्थाने पुनः मकारोत्तरवर्त्यकारः अनुनासिकः स्यात्। अतः इमौ इत्यनिष्टरूपं स्यात्। अभिधीयमानपदसत्त्वे तु नायं दोषः। तत्पदसत्त्वे तु त्यदादीनामः इत्यस्मिन् सूत्रे अकारस्य विधीयमानत्वात् तेन स्वसवर्णानां ग्रहणं न। तेन इदमः मकारस्य स्थाने अनुनासिक अकार प्राप्तिः नास्ति। सूत्रे यो निरनुनासिक अकारः श्रूयते त्यदादीनामः इत्यस्मिन् सूत्रे स एव मकारस्य स्थाने प्रवर्तते। तेन तदुत्तरं पररूपे कृते दकारोत्तरवर्त्यकारः निरनुनासिक एव अवशिष्यते। ततः परं पूर्वरूपे कृतेपि दश्च इति सूत्रेण मकार प्रवृत्त्युत्तरं तदानीमपि लक्ष्येन अनुनासिक अकारः श्रवणम्। अतः अभिधीयमानपदम् अणः विशेषणम् इत्यङ्गीकर्तव्यमेव। तद्वारा इमम् इत्यत्र मकारोत्तरवर्तिनः अकारस्य अनुनासिकत्वं वार्यते। तथा च
अविधीयमानपदम् अणः विशेषणमित्यवश्यम् अङ्गीकर्तव्यम्। तदुत्तरम् अविधीयमानपदम् उदितः विशेषणं नास्ति। यदि उदितः अपि विशेषणं स्यात् कः दोषः इत्यस्मिन् विषये अत्र चर्चां कुर्मः। अत्र सूत्रे अविधीयमान इत्येतत् अण एव विशेषणं न तु उदितः। तेन उद्देश्यभूतः विधेयभूतः निमित्तभूतः च उदित स्वसवर्णान् गृह्णाति इत्यर्थः सिद्ध्यति। यदि अविधीयमान इत्येतत् उदितः अपि विशेषणं स्यात् तर्हि विधेयभूतः उदित स्वसवर्णान् न गृह्णीयात्। उद्देश्यभूतः निमित्तभूतः च उदित एव स्वसवर्णान् गृह्णाति इत्यर्थः स्यात्। तेन कुहोश्चुः इत्यत्र चुशब्देन उदिता स्वसवर्णानां ग्रहणं न स्यात्। तथा सति अभ्यासस्थस्य कवर्गस्य चकार एव आदेशत्वेन स्यात् कुहोश्चुः इति सूत्रेण। एवं सति जगाम इति रूपं न स्यात्। कथं सिद्ध्यति इदं जगाम इति रूपम्? आदौ पश्यामः। गमधातोः प्रथमपुरुषैकवचने लिटि कृते तस्य स्थाने तिपि तस्य स्थाने नलि च कृते गम नल इति स्थिते अनुबन्धलोपे तदुत्तरं द्वित्वे गम गम अ इति जाते अभ्याससंज्ञायां हलादिशेष इति सूत्रेण अभ्यासस्य आद्यलः शेषे तद्वारा मकार लोपे गगम अ इति जाते कुहोश्चुः इति सूत्रेण चुशब्देन चवर्गस्य उपस्थितौ बाह्य प्रयत्न साम्याच्च अभ्यासस्य गकारस्य जकारे तदुत्तरम् उपधायाः दीर्घे जगाम इति रूपं सिद्ध्यति। यदि अविधीयमान इत्येतत् उदितः अपि विशेषणं स्यात् तर्हि उद्देश्यभूतः उदित निमित्तभूत एव उदित सवर्णान् गृह्णाति इति कारणात् विधेयभूतस्य उदितः सवर्ण अग्राहकत्वात् अत्र विधेयभूतेन चुशब्देन चवर्गस्य उपस्थितिर्न भवति। तथा सति गमधातोः लिटि प्रथमपुरुषैकवचने गम गम अ इति स्थिते अभ्यासस्तस्य मकारस्य लोपोत्तरं गगम अ इति जाते अभ्यासस्तस्य गकारस्य चकारः एव आदेशत्वेन स्यात् न तु जकारः। तेन जगाम इति रूपं न स्यात्। अतः अविधीयमान पदम् उदितः अपि विशेषणं नास्ति इति वक्तव्यम्। अविधीयमान पदम् उदितः विशेषणं न। तद्वारा कुहोश्चुः इत्यत्र चुशब्देन चुत्वस्य विधीयमानत्वेपि तेन स्वसवर्णानां ग्रहणं तद्वारा चवर्गस्य उपस्थितौ बाह्यप्रयत्नसाम्यमादाय अभ्यासस्य गकारस्य जकारे जगाम इति रूपं सिद्ध्यति। अतः अविधीयमान पदम् उदितः विशेषणं न अपितु अन एव इति वक्तव्यम्। इतः परम् अणुदित् सवर्णस्य च प्रत्ययः इति सूत्रे वर्तमानो यो अन् प्रत्याहारः सः अन् प्रत्याहारः कथं निष्पन्नः केन नकारेण अयं प्रत्याहारः कृतः इति विषयमधिकृत्य अत्र प्रस्तौमि। अणुदित् सवर्णस्य च प्रत्ययः इत्यस्मिन् सूत्रे अन् शब्दः उपात्तः वर्तते। अन् इति कश्चन प्रत्याहारः। स च अन् प्रत्याहारः द्विधा सिद्ध्यति। तद्धि माहेश्वरसूत्रेषु अनुबन्धः नकारः उभयत्र उपदिष्टः। इत्सम्यकः नकारः उभयत्र उपदिष्टः। ऐवुन् इत्यस्मिन् सूत्रे लन् इत्यस्मिन् सूत्रे च ऐवुन् इति सूत्रस्थ नकारेणापि अन् प्रत्याहारः सिद्ध्यति। लन् सूत्रस्थ नकारेणापि अन् प्रत्याहारः सिद्ध्यति। एवं सति सूत्रे अस्मिन् उपात्तः अन् प्रत्याहारः ऐवुन् सूत्रस्थ नकारेण कृतः प्रत्याहारो वा लन् सूत्रस्थ नकारेण कृतः प्रत्याहारो वा इति संशयः जायते। अणुदित् सूत्रे एव अन् प्रत्याहारः लन् सूत्रस्थ नकारेण कृतः प्रत्याहारः। अणुदित् सूत्रं विहाय अन्येषु सूत्रेषु यत्र के अणः उरन् रपरः ढ्रलोपे पूर्वस्य दीर्घोणः अणोप्रगृहस्य अनुनासिकः इत्यादिषु सूत्रेषु श्रूयमानः यः अन् प्रत्याहारः स च अन् प्रत्याहारः ऐवुन् इति सूत्रस्थ नकारेण कृतः प्रत्याहारः। तथा च अन् प्रत्याहारः द्विधा सिद्ध्यति।
अनुदित सूत्रे परेण नकारेण कृतः प्रत्याहारः तत्सूत्रं विहाय अन्यत्र वर्तमानः अण् प्रत्याहारः पूर्वेण नकारेण कृतः अण् प्रत्याहारः इति ज्ञायते। तर्हि सद्यः प्रश्नः मनसि उदेति, कथं ज्ञातुं शक्यते, कथमयं विषयः ज्ञातः, अस्मिन् सूत्रे वर्तमानः अण् प्रत्याहारः लन् सूत्रस्थनकारेणैव कृतः इति। तदेतदत्र निरूप्यते। अत्र किं प्रमाणम् इति, अनिदित् सूत्रे एव अण् प्रत्याहारः लन् सूत्रस्थनकारेण कृतः प्रत्याहारः। अत्र प्रमाणं किमिति चेत् उच्यते, अत्र च उर्ऋत् इति सूत्रे तपरत्वमेव प्रमाणम्। उपधायाः ऋवर्णस्य स्थाने ऋत् स्याद्वा चङ् परे नौ इत्यस्य सूत्रस्य अर्थः। कृत संशब्दने धातोः निजन्तात् लुङि अडागमे चङि अनुबन्धलोपे कृत ई आत् इति स्थिते उर्ऋत् इति सूत्रेण उपधायाः दीर्घस्य ऋकारस्य स्थाने ह्रस्वे ऋकारे उपधायाश्च इति सूत्रेण इत्वे रपरत्वे तदुत्तरं द्वित्वे अभ्यासस्य आद्यलः शेषे अचीकृतत् इति रूपं सिद्ध्यति। उर्ऋत् इति सूत्रे तपरकरणं तु उपधायाः दीर्घस्य ऋकारस्य ह्रस्वः ऋकार एव यथा स्यात् न तु दीर्घः इत्येतदर्थम्। यदि अणुदित् सूत्रे अण् प्रत्याहारः पूर्वेण नकारेण स्यात् तर्हि ऋकारेण सवर्णग्रहण अप्रसक्त्या सवर्णग्रहण वारणाय कृतमिदं तपरकरणं व्यर्थं भवति। अतः व्यर्थं सत् अणुदित् सूत्रे विद्यमानः अण् प्रत्याहारः परेण नकारेण कृतः इति ज्ञापयति। परेण नकारेण अण् प्रत्याहार पक्षे ऋकारेणापि स्ववर्णानां ग्रहण संभवात् तद्वारणाय दीर्घस्य ऋकारस्य ह्रस्वः ऋकार एव यथा स्यात् इत्येतदर्थं तपरकरणं चरितार्थं दृश्यते। तथा च उर्ऋत् इति सूत्रे यत् तपरकरणं वर्तते ऋकारस्य तदेव अणुदित् सूत्रे अण् प्रत्याहारः परेण नकारेण कृतः प्रत्याहारः इत्यत्र ज्ञापकम् इत्यायाति। एतदुत्तरं तपरस्तत्कालस्य इति सूत्रार्थं पश्यामः। तपरसूत्रस्य अर्थः इदानीं निरूप्यते। तपरस्तत्कालस्य इति सूत्रं, तपरः तत्कालस्य इति पदच्छेदः, तस्य कालः तत्कालः तस्य तत्कालस्य अणुदित् सवर्णस्य च प्रत्ययः इत्यस्मात् सूत्रात् अण् इति पदम् अनुवर्तते। तपर इत्येतत् अणः विशेषणम्। तपर शब्दे द्विधा विग्रहः क्रियते, तः परः यस्मात् सः अण् तपरः अथवा तात्परः यः अण् सः तपरः इति। अर्थात् तपरः इत्यत्र बहुव्रीहि समासः तत्पुरुष समासः च आश्रीयते। तथा च तपरः अण् तत्कालस्य सम्यः स्यात् इति सूत्रार्थः लभ्यते। तस्य कालः इत्यत्र तत्शब्देन तपरः अण् परामृश्यते। तस्य कालः इत्यत्र तस्य इति पदस्य तपरस्य अणः इत्यर्थः। तत्कालः इति शब्दस्य तपरस्य अणः कालः इत्यर्थः। यः अण्वर्णः तपरः सः तपरस्य अण्वर्णस्य यः कालः तस्य सम्यः भवति इति सूत्रार्थः सिद्ध्यति। उदाहरणार्थम् अत् इति अण्वर्णः अकारः तपरः, तस्य तपरस्य अकारस्य यः कालः एकमात्रा स एव कालः तपरः अयं तपर तस्य कालस्य अयं तपरः अण्वर्णः अकारः सम्यः भवति इति अर्थः लब्धः। एवं इत् उत् इत्यादावपि ज्ञेयः। यः अण्वर्णः तपरः भवति सः तत्कालिकानां वर्णानां सम्या भवति। तेन अत् इत् उत् इत्येते अण्वर्णाः तपराः तत्कालिकानां ह्रस्वानामेव सम्यकाः भवन्ति। ऋत् इति द्वादशानां सम्या भवति। ऋवर्णयोः सावर्ण्यस्य उक्तत्वात्। एत् ऐत् ओत् औत् इत्येते अण्वर्णाः तपराः तत्कालिकानां दीर्घानां वाचका भवन्ति। इत ऊर्ध्वं तपरसूत्रस्य नियमत्वम् अधिकृत्य निरूप्यते। अणुदित् सूत्रेण अण् स्वसवर्णान् गृह्णाति इति प्रतिपादितमासीत्। तथा च अ इति ह्रस्वदीर्घप्लुतानाम् अष्टादशानां संज्ञा भवति इति तेनैव सह अर्थः लब्धः।
पुनः तपरस्तत्कालस्य इति सूत्रेण तपरः अण्वर्णः तत्कालस्य संज्ञः भवति इति किमर्थमुच्यते? अस्य अर्थस्य पूर्वसूत्रेणैव सिद्धे इदं सूत्रं व्यर्थं सत् सिद्धे सत्यारभ्यमानो विधिः नियमाय भवति इत्युक्तत्वात् तपरस्तत्कालस्य इति इदं सूत्रं नियमसूत्रं भवति। नियमो नाम इतरव्यावृत्तिः। यः तपरः अण्वर्णः सः तत्कालस्यैव संज्ञः भवति, न तु तदतिरिक्तयोः कालयोः इति नियमः क्रियते। तदेव उक्तं सिद्धान्तकौमुद्यां तः परः यस्मात् तात्परः च उच्चार्यमाणः समकालस्यैव संज्ञः स्यात् तेन अत् इत् इत्यादयः षण्णां षण्णां संज्ञाः ऋत् इति द्वादशानाम् इति। अतः यः अण्वर्णः तपरः तेन तपरेण अण्वर्णेन स्वकालस्यैव ग्रहणं भवति, न तु दीर्घस्य वा न तु प्लुतस्य वा इति अत्र एकः विषयः समाप्यते। इत ऊर्ध्वं तपर शब्दे विग्रहद्वयाश्रयेण प्रयोजनम् इत्यमुं विषयम् अधिकृत्य पश्यामः। तपर शब्दे द्विधा विग्रहः क्रियते। तः परः यस्मात् सः अण् तपरः अथवा तात्परः यः अण् सः तपरः इति वा। अर्थात् तपरः इत्यत्र बहुव्रीहि समासः तत्पुरुष समासश्च आश्रीयते। आदौ तपर शब्दे तत्पुरुष समासाश्रयणस्य प्रयोजनं किम् इति पश्यामः। अर्थात् एकः समासः अलम् अन्यतर विग्रह अलम् किल, अत्र किमर्थम् उभयता विग्रहः आश्रयणीयः इति प्रश्नं मनसि निधाय उभयोरपि समासयोः अत्र प्रयोजनसत्वात् तदेतदत्र निरूप्यते। आदौ तत्पुरुष समासस्याश्रयने किं प्रयोजनम् इति पश्यामः। तपर शब्दे यदि बहुव्रीहि समास एव आश्रीयते तदा अदेङ्गुणः इति सूत्रे अकारस्यैव तपरत्वं स्यात्, न तु एङः। तथा सति गुणः इति संज्ञा दीर्घयोः एकार औकारयोरेव इष्टा, सा प्लुतैकार औकारयोरपि स्यात्। यतः तपरः अणेव तत्कालस्यैव संज्ञः भवति। अस्याम् अवस्थायां बहुव्रीहि समासमात्राश्रयने एङ् तु न तपरः इदानीं तकारात् परत्र विद्यमानत्वात्। तकारः परः यस्माद् इत्युक्ते अकार एव तपरः जायते, एङः तपरत्वं नास्ति। एवं सति अवर्णाद् अचिपरे गुण एकादेशः स्याद् इत्यर्थकेन आद्गुणः इति सूत्रेण रमा ईशः इत्यस्मिन् लक्ष्ये गुणे कर्तव्ये गुणसंज्ञा तु प्लुतैकारौकारयोरपि सत्वात् स्थानसाम्येन आकारेकारयोः आकारस्य ईकारस्य च स्थाने दीर्घप्लुतैकारयोः प्राप्तयोः। तत्र पुनः अन्यतरवर्णस्य आदेशत्ववारणाय मात्रासाम्यम् आश्रित्य प्लुतैकारः प्रसज्येत। तथा सति रमेशः इत्यनिष्टरूपं स्यात्। तद्वारणाय तत्पुरुषसमासोऽप्यत्र आश्रयणीयः। तथा सति एङः अपि तपरत्वं सिद्ध्यति। तत्पुरुषसमासाश्रयने तकारात् परो यो अन् सोऽपि तपरः इति कथ्यते। तथा च तकारात् एङः अपि परत्वात् एङ् अपि तपरः जायते। अतः एङ् तत्कालस्यैव संज्ञा इत्यतः गुणसंज्ञा केवलं दीर्घैकारौकारयोरेव वर्तते इति कारणात् प्लुतवर्णयोः गुणसंज्ञाया अभावात् रमा ईशः इत्यत्र स्थानसाम्यात् दीर्घस्य एकारस्यैव प्रसक्तिः इति रमेशः इति इष्टं सिद्ध्यति। अतः अत्र रमेशः इत्यत्र प्लुतवारणरूपो दोषः वारितः। अतः तत्पुरुषसमासोऽपि आश्रयणीयः। इतः परं तपरः इत्यस्मिन् शब्दे बहुव्रीहि समासस्य आश्रयने किं प्रयोजनम् इति विषयमधिकृत्य पश्यामः। यदि तपरः इत्यत्र तत्पुरुषसमास एव आश्रियेत तर्हि अदेङ्गुणः इत्यस्मिन् सूत्रे एङः एव तपरत्वं स्यात्, न तु अकारस्य। अतः गुणः इति संज्ञा अष्टादशानाम् अकाराणां च स्यात्। यतः तः परः यस्मात् इति बहुव्रीहि समासानाश्रयने अकारस्य तपरत्वं न स्यात्। तथा सति कृष्ण ऋद्धिः इत्यत्र स्थानसाम्यात् रपरः सन् अवर्णः प्रवर्तते। अकारस्य ऋकारस्य च स्थाने
अष्टादशानाम् अकाराणां प्रसक्तौ इतरवारणाय पुनः मात्रासाम्यम् आश्रीयते। तथा सति कृष्ण इत्यत्र अकारः एकमात्रिकः, ऋद्धिः इत्यत्र ऋकारः द्विमात्रिकः, अतः दीर्घः आकारः रपरः सन् प्रवर्तेत। तथा सति अनिष्टरूपं स्यात्, तद्वारणाय बहुव्रीहि समासोऽप्यत्र आश्रीयते। एवं सति अकारोऽपि तपरः भवति। अकारस्यापि तपरत्वात् तेन अकारेण केवलं ह्रस्वानां षण्णामेव अकाराणां ग्रहणं, न तु दीर्घस्य अकारस्य वा दीर्घप्लुतस्य अवर्णस्य वा। अतः गुणः इति संज्ञा केवलं ह्रस्वस्य अकारस्यैव सिद्ध्यति, न तु दीर्घप्लुतयोः अवर्णयोः। अतः कृष्ण ऋद्धिः इत्यत्र न दीर्घस्य आकारस्य प्रसक्तिः, केवलं ह्रस्व अकार एव रपरः सन् अकारस्य ऋकारस्य च स्थाने प्रवर्तते। अतः तपर शब्दे बहुव्रीहि समासोऽप्याश्रयणीयः, येन अकारस्य च तपरत्वं सिद्ध्येत्। तथा च तपरः इत्यस्मिन् शब्दे तत्पुरुष समासोऽप्याश्रयणीयः, बहुव्रीहि समासोऽप्याश्रयणीयः। तत्पुरुष समासाश्रयने रमेशः इत्यादौ प्लुतवारणं प्रयोजनं, बहुव्रीहि समासाश्रयने कृष्णर्धिः इत्यत्र दीर्घादेशवारणं प्रयोजनम् इति प्रयोजनं वर्तते। अतः समासद्वयमपि अत्र तपर शब्दे कर्तव्य एव।